प्रतूर्तं वाजिन् प्रतूर्तमिति प्रतूर्तं वाजिन्नाद्रव आद्रव द्रववरिष्ठां वरिष्ठामनु अनुसंवतम् संवतमिति संवतम् दिविते ते जन्म जन्म परमम् परममन्तरिक्षे अन्तरिक्षे तव तव नाभिः नाभिः पृथिव्याम् पृथिव्यामधि अधियोनिः योनिरित् इन्द्याघाग्ने रासाभम् रासाभै युवम् युवमस्मिन् अस्मिन् यामे यामे विषन्वसु विषन्वसु इति विषन् वसु अग्निम् भरन्तम् भरन्तमस्मयुम् अस्मयुमित्यस्मयुम् योगे योगे तवस्कारम् योगे योग इति योगे योगे तवस्तारम् वाजे वाजे तवस्तारमिति तवः कारम् वाजे वाजे हवामहे वाजे वाजे इति वाजे वाजे हवामह इति हवामहे सखाय इन्द्रम् इन्द्रमूतये ऊतय इत्यूतये प्रतोर्वन्ये हि प्रतोर्वन्निति प्रतोर्वन् ये हि ह्यवक्रामन् अवक्रामन्नषष्टीः अवक्रामन्नित्यवक्रामन् नषष्टि रुद्रस्य रुद्रस्य गाणापत्यम् गाणापत्यम् मयो भूः गाणापत्यमिति गाणपत्यम् मयो भूरेहि मयो भूरिति मयः भूः ये हि इह्युरो उर्वन्तरिक्षम् अन्तरिक्षम् वीः इः स्वस्तिजो योतिः स्वस्तिजो योतिरभायानि स्वस्तिजो योतिरिति स्वस्ति गौ योतिः अभायानि कृण्वन् कृण्वन् पोष्णा पोष्णा सयुजाः सयुजाः सः सयुजेति स युजाः सः पृथिव्याः पृथिव्याः सतस्तात् सतस्तादग्निम् सतस्थादिति सतस्थादे अग्निम् पोरीष्यम् पुरीष्यमङ्गिरस्वते अङ्गिरस्वदाभार आभार भराच्छ अच्छेमः इमो भरिष्यामः भरिष्याम इति भरिष्यामः अम्बग्निः अग्निरुषसाम् उषसामग्रम् अग्रामक्षत् अरक्षदनु अन्वहानि अहानि प्रथमः प्रथमो जातवेदाः जातवेदा इति जातवेदाः अनुसूर्यस्य सूर्यस्य पुरुत्रा पुरुत्रा च पुरुत्रेति पुरुत्रा च रश्मीन् रश्मीननु अनुद्यावाः पृथिवी द्यावाः पृथिवी आदग्रन्थ द्यावाः पृथिवी इति द्यावाः पृथिवी आतदन्थ ततन्थेति ततन्थ आगत्य वाजी आगत्येत्यागत्य वाज्यध्वानम् अध्वानाम् सर्वाः सर्वा मृधाः मृधो वि विधूनुते धूनुत इति धूनुते अग्नीयम् सधस्ते सधस्ते महति सधस्त इति सधस्थे महति चक्षुषा चक्षुषानि निचिकीषते चिकीषत इति चिकीषते आक्रम्य वाजिन् आक्रम्येत्याक्रम्य वाजिन् पृथिवीम् पृथिवीमग्निम् अग्निमिच्छा इच्छरुचा रुचात्मम् त्वमिति त्वम् भूमेरवृत्ताय वृत्ताय नः नो ब्रूहि ब्रूहि यताः यतः खनेम खनेम तम् तम् वयम् वयमिति वयम् द्यौस्ते ते पृष्ठम् पृष्ठम् पृथिवी पृथिवी सतस्थम् सतस्थमात्मा सतस्थमिति सतस्थम्
आत्मान्तरिक्षम् अन्तरिक्षाम् समुद्रः समुद्रो योनिः योनिरिति योनिः विख्याय चक्षुषा विख्यायेति विख्याय चक्षुषा त्वम् त्वमभि अभितिष्ठ तिष्ठपृतन्यतः पृतन्यत इति पृतन्यतः उत्क्राम क्राम महते महते सौभागाय सौभागायास्मात् अस्मादास्थानात् आस्थानाद्रविनोदाः आस्थानादित्या स्थानात् द्रविनोदा वाजिन् द्रविनोदा इति द्रविणः ताः वाजिन्निति वाजिन् वयज्ञस्याम श्याम सुमतौ सुमतौ पृथिव्याः सुमता इति सुमतौ पृथिव्या अग्निम् अग्निम् खनन्तः खनन्त उपस्थे उपस्थे अस्याः उपस्थ इत्युपस्थे अस्या इत्यस्याः उदक्रमीर् अक्रमीर्द्रविनोदाः द्रविनोदा वाजी द्रविनोदा इति द्रविणः दाः वाज्यर्वा अर्वाकाः अकस्सु अकरित्यकाः सुलोकम् लोकाम् सुकृतम् सुकृतम् पृथिव्याम् सुकृतमिति सुकृतम् पृथिव्यामिति पृथिव्याम् ततःखनेम खनेम सुप्रतीहीकम् सुप्रतीहीकमग्निम् सुप्रतीहीकमिति सुप्रतीहीकम् अग्निग्रस्वाहा स्वरुहानाः स्वरिति स्वाहा रुहाना अधि अधिनाकम् नाकमुत्तमम् उत्तममित्युत्तमम् आत्वा त्वादिघर्मि जिघर्मि मनसा मनसा घृतेन घृतेन प्रतिक्षियन्तम् प्रतिक्षियन्तम् भुवनानि प्रतिक्षियन्तमिति प्रतिक्षियन्तम् भुवनानि विश्वा विश्वेति विश्वा ऋसन्तीरश्चा तिरश्चा वयसा वयसा बृहन्तम् बृहन्तम् विचिष्ठम् विचिष्ठमन्नैः अन्नैरभसम् रभसम् दृशानम् दिशानमिति दिशानम् आ विश्वताः विश्वतः प्रत्यञ्चम् प्रत्यञ्चम् जिघर्मि जिघर्म्यरक्षसा अरक्षसा मनसा मनसा तत् तद्युषेत युषेतेति युषेत मर्यश्रेयस्पृहयद्वर्णः मर्यश्रीरिति मर्यश्रीः स्पृहयद्वर्ण अग्निः स्पृहयद्वर्ण इति स्पृहयत् वर्णः अग्न्यर्णा नाभिमिषे अभिमिषे तन्वाः अभिमिष इत्यभिमिषे तन्वा जद्भूराणः जद्भूराण इति जद्भूराणः परिवाजपतिः वाजपतिः कविः वाजपतिरिति वाजपतिः कविरग्निः अग्निर्हव्यानि हव्यान्यक्रमीत् अक्रमीदित्यक्रमीत् दधद्रत्नानि रत्नानि दाशुषे दाशुष इति दाशुषे परित्वा त्वाग्ने अग्ने पुरम् वरपुरम् वयम् वयम् विप्रम् विप्राम् सहस्य सहस्य धीमहि धीमहीति धीमहि द्विषद्वर्णम् दिवे दिवे द्विषद्वर्णमिति द्विषद् वर्णम् दिवे दिवे भेत्तारम् दिवे दिव इति दिवे दिवे भेत्तारम् भङ्गुरावताम् भङ्गुरवतामिति भङ्गुरवताम् त्वमग्ने अग्ने द्युभिः युभिराशुसुक्षणीः युभिर्युभिः आशुसुक्षणीरग्रः अभ्योऽश्मानः अश्मानस्तेभ्यः अश्मानस्त्वरि परीति परि वनेभ्य ओषधीभ्यः ओषधीभ्यो नृणाम् नृणान् नृपते नृपते जायसे नृपत इति नृपते जायसे शुचिः शुचिरिति शुचिः पृथिव्याः सदस्थाः सदस्थादग्निम् सदस्थादिति सध
स्तापि अग्निम् पूरीष्यम् पुरीष्यामङ्गिरस्वति अङ्गिरस्वत्खनामि खनामीति खनामि ज्योतिष्मन्तम् त्वाग्ने अग्ने सुप्रतीकम् सुप्रतीकमजस्रेण सुप्रतीकमिति सुप्रतीकम् अजस्रेण भानुना भानुनादीद्यतम् दीद्यतमिति दीद्यतम् शिवम् प्रजाभ्याः प्रजाभ्यो हींसन्तम् प्रजाभ्ययिति प्रजाभ्याः अहींसन्तम् पृथिव्याः पृथिव्याः सतस्थात् सतस्थादग्निम् सतस्थादिति सतस्थात् अग्निम् पुरीष्यम् पुरीष्यमङ्गिरस्वति अङ्गिरस्वत्खनामः खनाम इति खनामः अपाम् पृष्ठम् पृष्ठमसि असि योनिः योनिरग्नेः अग्नेः समुद्रम् समुद्रमभितः अभितः पिन्वमानम् पिन्वमानमिति पिन्वमानम् बद्धमानो महान् महाच आच च पुष्करे पुष्करे दिवः दिवो मात्रजा मात्रजा वरिम्णा वरिम्णा प्रथस्व प्रथस्वेति प्रथस्व शर्म च स्थः स्थो वर्म वर्म च स्थः स्थोच्छिद्रे अच्छिद्रे बहुले अच्छिद्रे इत्यच्छिद्रे बहुले उभे बहुले इति बहुले उभे इत्युभे यजस्वती सं यजस्वती इति यजस्वती संवसाथाम् असाथाम् घृतम् घृतमग्निम् अग्निम् पुरीष्यम् पुरीष्यमिति पुरीष्यम् संवसाथाम् असाथाग्रस्वर्विदा स्वर्विदाः समीची स्वर्विदेति स्वः विदाः समीची उरसा समीची इति समीची पुरसात्मनाः त्मने यत्मनाः अग्निमन्तः अन्तद्भरिष्यन्ति भरिष्यन्ति ज्योतिष्मन्तम् भरिष्यन्ति इति भरिष्यन्ति ज्योतिष्मन्तमजस्रम् अजस्रमिति इदिति पुरीष्योऽसि असि विश्वभाराः विश्वभारा अथर्वा विश्वभारा इति विश्वभाराः अथर्वा त्वा त्वा प्रथमः प्रथमोनिः निरामन्थते अमन्थदग्ने अग्न इत्यग्ने त्वामग्ने अग्ने पुष्करात् पुष्करादधि अध्यथर्वा अथर्वाणिः निरामन्थत अमन्थतेत्यामन्थत मोऽध्वा विश्वस्य विश्वस्य वाघताः वाघत इति वाघताः तमुत्वा ऊन्युत्यो त्वा दध्यम् दध्यम् ऋषिः ऋषिः पुत्रः पुत्र ईधे ईधे अथर्वणः अथर्वण इत्यथर्वणः वृत्रहणम् पुरन्दरम् वृत्रहनमिति वृत्रहनम् पुरन्दरमिति पुरम् दरम् तमुत्वा ऊयुत्योरम् त्वा वाच्यः वाच्यो वृषा वृषासम् समीधे ईदे दस्युहन्तामम् दस्युहन्तामिति दस्युहम् तामम् धनञ्जयाम् रणे रणे धनञ्जयमिति धनम् जयम् रणे रण इति रणे रणे सीदहोतः होतस्वे होत इति होतः स्वौ लोके ऊन्युत्यून् लोके चिकित्वान् चिकित्वान् साधया साधया यज्ञम् यज्ञाम् सुकृतस्य सुकृतस्य योनौ सुकृतस्येति सुकृतस्य योना इति योनौ देवावीर्देवान् देवावीरिति देव अवीः देवान् हविषाः हविषाः यजासि यजास्यग्ने अग्ने बृहत् बृहद्यजमाने यजमाने वयाः वयोधाः याग
अभितीनाः विहोताः होतृषदने होतृषदने विदानः होतृसदन इति होतृ सदने विदानस्तेषः तेषो दीदिवान् दीदिवाम् आसदत् दीदिवानिति दीदि पान् असदत् सुदक्षाः सुदक्ष इति सुदक्षाः अदब्धव्रतप्रमतिर्वसिष्ठः अदब्धव्रतप्रमतिरित्यबद्धव्रतप्रमतिः वसिष्ठः सहस्रम्वरः सहस्रम्वरशुचीजिह्वः सहस्रम्वर इति सहस्रम् वरः शुचीजिह्वो अग्निः शुचीजिह्व इति शुचीजिह्वः अग्निरित्यग्निः सां सीदस्व सीदस्व महान् महासि असि शोचस्व शोचस्व देवमीतामः देवमीताम इति देव ीतामः विधूमम् धूममग्ने अग्ने अरुषम् अरुषम् मीयेद्य मीयेद्य सृज सृज प्रशस्त प्रशस्तदर्शतम् प्रशस्तेति प्रशस्त दर्शतमिति दर्शतम् अपो देवीः देवीरुप उपसृज सृज मधुमतीः मधुमतीरयक्ष्माय मधुमतीरिति मधु मतीः अयक्ष्माय प्रजाभ्याः प्रजाभ्यैति प्रजाभ्याः तासामास्थानाः ते आस्थानादुते आस्थानादित्या स्थानादे उज्जीहताम् जिगतामोषाधयः ओषाधयः सुविप्पलाः सुविप्पला इति सुविप्पलाः सन्दे ते वायुः वायुम् मातरिष्वा मातरिष्वा दधातु दधातु उत्थानायाः उत्थानाया हृदयम् हृदयम् यदि यद्विकस्तम् विकस्तमिति विकस्तम् यो देवानाम् देवानाम् चरसि चरसि प्राणसेन प्राणसेन कस्मै कस्मै देव देववषटे वषाणस्तु अस्तु तुभ्यम् तुभ्यमिति तुभ्यम् सुजातो ज्योतिषा सुजात इति सुजातः ज्योतिषा सह सह शर्म शर्मवरूथम् वरोचमासजते आसजते असदत्स्वाहा स्वरिति स्वाहा वासो अग्ने अग्ने विश्वरूपम् विश्वरूपांसम् विश्वरूपमिति विश्वरूपम् संयजस्व ययस्व विभावसो विभावसो इति विभावसो उदुतिष्ठ ऊन् तिष्ठ स्वध्वरा स्वध्वरा वा स्वध्वरेति सु अध्वरा अवानः नो देव्या देव्या धिया धियेति धिया दिशे च भासा भासा बृहता बृहता सुशुक्वनीः सुशुक्वनिराग्ने सुशुक्वनिरिति सुशुक्वनीः आग्ने अग्ने याहि याहि सुषष्टिभिः सुषष्टिभिरिति सुषष्टिभिः ऊर्ध्वपूषुणाः ऊयित्यून् सुनाः न ऊतये ऊतये तिष्ठा तिष्ठाः देवः देवो न सविता सवितेति सविता ऊर्ध्वो वाजस्य वाजस्य सनीता सनीता यत् यदङ्गिभिः अङ्गिभिर्वागद्भिः अङ्गिभिरित्यङ्गिभिः वागद्भिर्विश्वयामहे वागद्भिरिति वागद्भिः विह्वयामह इति विह्वयामहे स जातः जातो गर्भाः गर्भो असि असि रोदस्योः रोदस्योरग्ने अग्ने चारुः चारुर्विभृतः विभृत ओषधीषु विभृत इति विभृतः ओषधीषु इत्योषधीषु चित्रशिशुः शिशुः परि
परितमाग्नसि तमाग्रस्रक्तून् अक्तून् प्रमातृभ्याः मातृभ्यो अधि मातृभ्यैति मातृभ्याः अधिकमिक्रदत् कमिक्रदद्गाः गा इति गाः स्थिरोभाव भवेद्वङ्गः वेद्वङ्ग आसुः वेद्वङ्गयुति वेलो अङ्गः आसुर्भव भवी वाद्यर्वन् अर्वन्नित्यर्वन् पृथुर्भव भव सुषदाः सुषदस्त्वम् सुषद इति सुषदाः त्वमग्नेः अग्नेः पुरीषवाहनः पुरीषवाहन इति पुरीष वाहनः शिवो भव भव प्रजाभ्यः प्रजाभ्यो मानुषीभ्यः प्रजाभ्यैति प्रजाभ्यः मानुषीभ्यस्त्वम् त्वमङ्गिरः अङ्गिर इत्यङ्गिरः माद्यावापृथिवी द्यावापृथिवी अभि द्यावापृथिवी इति द्यावापृथिवी अभिशोचीः शोचीयन्मा मान्तरिक्षम् अन्तरिक्षम् मा वनस्पतीम् वनस्पतीमिति वनस्पतीम् प्रैतु एतु वाजी वाजी कनिक्रदत् कनिक्रदम् नानादत् नानादद्रासभः रासभस्पत्त्वा पत्वे पत्त्वा भरम् अग्निम् अग्निम् पुरीष्यम् पुरीष्यम् मा पादि आद्यायुषः आयुषः पुरा पुरेति पुरा वृषाग्निम् अग्निम् वृषाणम् वृषाणम् परम् परम् नवाम् अपाम् गर्भम् गर्भाम् समुद्रियम् समुद्रियमिति समुद्रियम् अग्न आयाहि आयाहि याहि वीतये वीतय इति वीतये ऋताम् सत्यम् सत्यमृतम् ऋताम् सत्यम् सत्यमग्निम् अग्निम् पूरीष्यम् पुरीष्यामङ्गिरस्वत् अङ्गिरस्वद्धारामः भराम इति भरामः ओषधय प्रति प्रति मोदध्वम् मोदध्वमग्निम् अग्निमेतम् एताम् शिवम् शिवमायन्तम् आयन्तमभि आयन्तमित्या यन्तम् अभ्यत्र अत्र युष्माः युष्मा इति युष्माः यस्यन् विश्वाः यस्यन्निति वि अस्यन् विश्वा अनीराः अनीरा अमीवाः अमीवा निषीदन् निषीदन्नः निषीदन्निति निषीदन् नो अप अप दुर्मतिम् दुर्मतिम् जहि दुर्मतिमिति दुर्मतिम् जहीति जहि ओषधय प्रति प्रति गृभ्णीत गृभ्णीतपुष्पावतीः पुष्पावतीः सुविप्पलाः पुष्पावतीरिति पुष्पावतीः सुविप्पला इति सुविप्पलाः अयम् वाः वो गर्भाः गर्भरित्तियाः ऋतुयप्रत्नम् प्रत्नाम् सधस्थम् सधस्थमासदत् सधस्थमिति सधस्थम् आसदत् असदित्यसदत् पाजसा पाजसा पृथुनाः पृथुना सोऽसूचानः सोऽसूचानो बाधस्व बाधस्वद्विषः द्विषो रक्षसाः रक्षसो अमीवाः अमीवा इत्यमीवाः सुशर्माणो बृहतः सुशर्माण इति सुशर्माणः बृहतः शर्माणि शर्माणि स्याम् श्यामग्नेः अग्नेरहम् अहाम् सुभवस्य सुभवस्य प्रणीतौ सुभवस्येति सुभवस्य प्रणीता इति प्रणीतौ आपो हि हिष्ठा स्थानयो भुवाः मयो भुवस्ताः मयो भुव इति मयः भुवाः ताः न गोद्ये गोद्ये दधातना
దధాతనేతి దధాతన మహేరణాయ ప్రణాయ చక్షసే చక్షసైతి చక్షసే యోవాహ శివతామః శివతామోరసాః శివతామయి శివ కామః రసస్తస్య తస్య భాజయత భాజయతేహ ఇహనాః నైతీనః ఉషతీరివ మాతరాః ఉషతీరివేత్యుషతీః ఇవ మాతర ఇతి మాతరాః తస్మాహరం అరం గమామ గమామ వః వో యస్య యస్య క్షయాయ క్షయాయ జిన్వథ జిన్వథేతి జిన్వథ ఆపో జనయథ జనయథ చ చనః నైతీనః మిత్రస్సాం సృజ్య సాం సృజ్య పృథివీం సాం సృజ్యేతి సం సృజ్య పృథివీం భూమిం భూమిం చ జ్యోతిషా జ్యోతిషా సహ సహేతి సహ సుజాతం జాతవేదసం సుజాతమితి సుజాతం జాతవేదసమయక్ష్మాయ జాతవేదసమితి జాత వేదసం అయక్ష్మాయ వాసం సాం సృజామి సృజామి ప్రజాభ్యః ప్రజాభ్యైతి ప్రజాభ్యః రుద్రాస్సాం సృజ్య సాం సృజ్య పృథివీం సాం సృజ్యేతి సం సృజ్య పృథివీం బృహత్ బృహజ్యోతిః జ్యోతిస్సం సమీధిరే ఈధిర ఇతీధిరే తేషాం భానుః భానురజస్రః అజస్రయిత్ ఇక్షుక్రః శుక్రో దేవేషు దేవేషు రోచతే రోచత ఇతి రోచతే సాం సృష్టాం వసుభిః సాం సృష్టామితి సం సృష్టాం వసుభిరుద్రైః వసుభిరితి వసుభిః రుద్రైర్ధీరైః ధీరైః కర్మణ్యాం కర్మణ్యాం మృదం మృదమితి మృదం అస్త్రాభ్యాం మృద్వీం మృద్వీం కృత్వా కృత్వా సినీవాలీ కృణోతు కృణోతు తాం తామితి తా సినీవాలీ శూకపర్దా సుఖపర్దా సుకురీరా సుఖపర్దేరీషు కపర్దా సుకురీరా సోపసా సుకురీరేతి సుకురీరా సోపసేతి సుపసా సా తుభ్యం తుభ్యమదితే మదితే మహీ మహ్యోఖాం ఓఖాం ముఖాం దధాతు దాతు హస్తయోః హస్తయోరితి హస్తయోః ఉఖాం కృణోతు కృణోతు శక్త్యా శక్త్యా బాహుభ్యాం బాహుభ్యామదీతిః బాహుభ్యామితి బాహుభ్యాం అదీతిర్ధియా ధీయతి ధియా మాతా పుత్రం పుత్రం యథా యథోపస్థే ఉపస్థే సా ఉపస్థ ఇత్యుప స్థే సాగ్నిం అగ్నిం బిభర్తు బిభర్తు గద్భే గద్భ ఏత్యా మఖస్య శిరాః శిరోసి అశివసావః వసావస్త్వా త్వా కృణ్వంతు కృణ్వంతు గాయత్రేణ గాయత్రేణ ఛందసా ఛందసాంగిరస్వత్ అంగిరస్వద్ధ్రువ ధ్రువాసి అసి పృథివీ పృథివ్యాసి అసి ధారయ ధారయామయి మయి ప్రజా ప్రజాగ్నిరాయ ప్రజామితి ప్రజా రాజస్పోషం పోషం గోపత్యం గోపత్యాం సువీర్యం సువీర్యాం సజాతాన్ సువీర్యమితి సువీర్యం సజాతాన్ యజమానాయ సజాతానితి సజాతాన్ యజమానాయ రుద్రాః రుద్రాస్త్రైష్టోభేన త్రైష్టోభేనాంతరిక్షం త్రైస్తోభేనేతి త్రైస్తోభేన అంతరిక్షమాదిత్యాః ఆదిత్యా జాగ్రతేన జాగ్రతేన ద్యౌర్విశ్వే
विश्वे त्वा देवाः देवा वैश्वानराः वैश्वानरा कृण्वन्तु कृण्वन्त्वानुष्टुभेन आनुष्टुभेन छन्दसा आनुष्टुभेने चारु स्तुभेन छन्दसाङ्गिरस्वति अङ्गिरस्वध्रुवा ध्रुवासि असि दिशाः दिशोऽसि अस्य दित्यै अदित्यैरास्नाः रास्नासि अस्य दीतिः अदीतिष्ठे ते बिलम् बिलम् गृह्णातु गृह्णात्विति गृह्णातु कृत्वा यसा सा महीम् महीमुखाम् मुखाम् मृण्मयीम् मृण्मयीयोनिम् मृण्मयीमिति मृतीम् योनिमग्नये अग्नय इत्यग्नये पुत्रेभ्यः प्रायच्छते अयच्छदीतिः अदीतिश्रवयान् श्रवयामिति इतीति वसावस्त्वा त्वा धूपयन्तु धूपयन्तु गायत्रेण गायत्रेण छन्दसा छन्दसाङ्गिरस्वते अङ्गिरस्वद्रुद्राः रुद्रास्त्रैष्टोभेन त्रैष्टोभेनादित्याः त्रैस्तोभेनेदित्रैस्तोभेन आदित्या जागतेन जागतेन विश्वे विश्वे त्वा त्वा देवाः देवा वैश्वानराः वैश्वानरा धूपयन्तु धूपयन्त्वानुष्टुभेन आनुष्टुभेन छन्दसा आनुस्तुभेनेत्यानु स्तुभेन छन्दसाङ्गिरस्वते अङ्गिरस्वरिन्द्राः इन्द्रो वरुणः वरुणो विष्णोः विष्णुस्त्वा त्वा धूपयतु धूपयत्विति धूपयतु अदीतिष्ट्वा त्वा देवी देवी विश्वदेवव्यावती विश्वदेवव्यावती पृथिव्याः विश्वदेवव्यवतीति विश्वदेवव्यावती पृथिव्याः सधस्थे सधस्थे अङ्गिरस्वते सधस्थ इति सधस्थे अङ्गिरस्वत्खनतु खनत्ववट अवटदेवानाम् देवानाम् त्वा पत्नीः पत्नीरद्देवीः देवीयर्विश्वदेवव्यावतीः विश्वदेवव्यावतीयः पृथिव्याः विश्वदेवव्यवतीरिति विश्वदेवव्यावतीः पृथिव्यास्तधस्थे सधस्थे अङ्गिरस्वत् सधस्थ इति सधस्थे अङ्गिरस्वद्दधतु दधतु मुखे मुखे धिषणाः धिषणाः अभि अभि इन्धताम् इन्धताम् वरोत्रीः वरोत्रीः श्रवयन्तु श्रवयन्तु घ्नाः घ्नाः पतन्तु पतन्तु जनयः जनयोच्छिन्नपत्राः अच्छिन्नपत्रा इत्यच्छिन्नपत्राः मित्रस्य चर्षणीधृताः चर्षणीधृतो वाः चर्षणीधृत इति चर्षणीधृताः अवो देवस्य देवस्य सानसी सानसीति सानसी द्युम्नम् चित्रस्रावस्तमम् चित्रस्रावस्तममिति चित्रस्रावः तमम् देवस्त्वा त्वा सविता सवितोत् उद्वपतु वपतु सुपाणिः सुपाणिस्वम् गुरिः सुपाणिरिति सुपाणिः स्वङ्गुरिस्तु बाहुः स्वङ्गुरिरिति सु अङ्गुरिः सुबाहुरुता सुबाहुरिति सु बाहुः उतशक्त्याः शक्त्येति शक्त्याः अव्यथमाना पृथिव्याम् पृथिव्यामाशाः आशा दिशाः दिश आपृणा आपृणा वृणेति वृणा उत्थाय बृहति बृहती धावा भवोत् उदुतिष्ठा भूयित्यो तिष्ठध्रुवा ध्रुवात्वम् त्वमिति त्वम् मित्रैताम् एताम् ते तमुखाम् मुखाम् परि परि ददामि ददाम्यभित्यै अभित्या एषा एषा
मा भेदि भेदीति भेदि प्रसवस्त्वा त्वाच्छिन्दन्तु आच्छिन्दन्तु छिन्दन्तीति छिन्दन्तु आहूतिमग्निम् आहूतिमित्या हूतिम् अग्निम् प्रयुजम् प्रयुजग्रस्वाहा प्रयुजमिति प्राक्विजम् स्वाहा मनाः मना मेधाम् मेधाम् चित्तम् चित्तम् विज्ञातम् विज्ञातम् वाचः विज्ञातमिति विज्ञातम् वाचो विधृतिम् विधृतिमग्निम् विधृतिमिति विधृतिम् अग्निम् प्रयुजम् प्रयुजग्रस्वाहा प्रयुजमिति प्राक्विदम् स्वाहा प्रजापातये प्रजापातये मनवे प्रजापातये इति प्रजापातये मनवेऽग्नये अग्नये वैश्वानराय वैश्वानरायेति वैश्वानराय मासु सुभित्थाः मित्था मा मासु सुरीशः ऋषोऽम्ब अम्बधिष्णु धृष्णुवीरयस्व वीरयस्वसु स्वितिषु अग्निश्च चेदम् इदम् करिष्यतः करिष्यत इति करिष्यतः ब्रह्मस्व देवी देवि पृथिवी पृथिविस्वस्तये स्वस्तय आसुरी आसुरी माया माया स्वधया स्वधया कृता कृतासि असीत्यसि जुष्टम् देवेभ्यः देवेभ्य इदम् इदमस्तु अस्तु हव्यम् हव्यमरिष्टा अरिष्टा त्वम् त्वमुत् उदीः इहि यज्ञे यज्ञे अस्मिन् अस्मिन्नित्यस्मिन् द्रुरन्नः सर्पिरासुतिः द्रुरन्न इति द्रु अन्नः सर्पिरासुतिः प्रत्नः सर्पिरासुतिरिति सर्पिः आसुतिः रत्नो होता होता वरेण्यः वरेण्य इति वरेण्यः सहसपुत्रः पुत्रो अद्भूतः अद्भूत इत्यद्भूतः परस्य अधि अधि संवतः संवतो वरान् संवत इति संवतः अवराव अभि अभ्यातरा आतरा तरेतीतरा यत्राहम् अहमस्मि अस्मितान् ताम् परव अवेत्यव परमस्याः परावताः परावतो रोहितश्वः परावत इति परावताः रोहितश्व इह रोहितश्व इति रोहित् अश्वः इहागहि आगहि गहीति गहि पुरीष्यः पुरुप्रियः पुरुप्रियोऽग्ने पुरुप्रिय इति पुरुप्रियः अग्ने त्वम् त्वमन्तार तरा मृधाः मृध इति मृधाः यदग्ने अग्ने कानि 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 कानिचित् चिदाते आते ये दारूणि दारूणि दध्मसि दध्मसीति दध्मसि सर्वम् तत् तदस्तु अस्तु ते ते घृतम् घृतम् तत् तद्युषस्व युषस्व यविष्ठ्या यविष्ठेति यविष्ठ्या यदत्ति अत्योपजिह्वीका उपजिह्वीका यत् उपजिह्विकेत्युपजिह्वीका यद्वम्रः वम्र अधिसर्पति अधिसर्पतीत्यति सर्पति सर्वम् तत् तदस्तु अस्तु ते ते घृतम् घृतम् तत् तज्जोषस्व युषस्व यविष्ठा यविष्ठेति यविष्ठ्या अहरहरप्रजावम् अहरहरित्यहाः अहः अप्रजावम् हरन्तः अप्रजावमित्यप्रजावम् धरन्तोऽश्वायैव अश्वायैव तिष्ठते अश्वायैवेत्यश्वाय इव तिष्ठते घासम् घासमस्मै अस्मायित्यस्मै रायस्पोषेण
ओषेण सम् समिषा इषा मदन्तः मदन्तोऽग्ने अग्नेमा माते ते प्रतिवेशाः प्रतिवेशा ऋषाः प्रतिवेशा इति प्रतिवेशाः ऋषामेति ऋषाम नाभाः पृथिव्याः पृथिव्याः समिधाने समिधाने अग्नौ समिधान इति संविधाने अग्नौ रायः रायस्कोषाय कोषाय बृहते बृहते हवामहे हवामह इति हवामहे इदम् मदम् बृहदुःखम् इदम् मदमिति इदम् मदम् बृहदुःखम् यजत्रम् बृहदुःखमिति बृहत् दुःखम् यजत्रम् येतारम् येतारमग्निम् अग्निम् पृतनासु पृतनासु ससहिम् ससहिमिति ससहिम् यास्येनाः सेना अभीत्वरीः अभीत्वरीराम् व्याधिनीः अभीत्वरीरित्यधि इत्वरीः आव्याधिनीरुगणाः आव्याधिनीरित्याः राधिनीः उगणाभृता उतेत्युता ये स्तेनाः स्तेना ये च चतस्काराः तस्करास्तान् ताग्रस्ते ते अग्ने अग्नेऽपि अपि दधामि दधाम्यास्ये आस्य इत्यास्ये दग्रष्ट्राभ्याम् मलिम्लोन् मलिम्लोन् जम्भीः जम्भीस्तस्कारान् तस्कारा उता उतेत्युता हनुभ्याग्रस्तेनान् हनुभ्यामिति हनु स्तेनान् भगवः भगवस्तान् भगव इति भगवः ताभ्यस्त्वम् त्वम् खाद खादसुखादितान् सुखादितानिति सुखादितान् ये जनेषु जनेषु मलिम्लावः मलिम्लावस्तेनासाः स्तेनासस्तस्काराः तस्करावने वन इति वने ये कक्षेषु कक्षेष्वघायवाः अघायवस्तान् अघयवैत्यघयवाः ताग्रस्ते ते दधामि दधामि जम्भयोः जम्भयोरिति जम्भयोः यो अस्मभ्यम् अस्मभ्यमराचीयात् अराचीयाद्यः अराचीयादित्यराचीयात् यश्च स नः नोद्वेषते द्वेषते जनाः जन इति जनाः निन्दाद्यः यो अस्मान् अस्मान् जिप्सात् जिप्साच्च च सर्वम् सर्वम् तम् त्वमस्मसा मस्मसा कुरु कुर्विति गुरु साम् सीतम् मे साम् सीतमिति सम् सीतम् मे ब्रह्म ब्रह्म साम् सीतम् साम् सीतम् वीर्यम् साम् सीतमिति सम् सीतम् वीर्यम् बलम् बलमिति बलम् साम् सीतम् क्षत्रम् साम् सीतमिति सम् सीतम् क्षत्रम् जिष्णु जिष्णु यस्य यस्याहम् अहमस्मि अस्मि पुरोहीतः पुरोहीत इति पुरः हीतः उदेषाम् येषाम् बाहू बाहू अतिरम् बाहू इति बाहू अतिरमुत् उद्वच्चाः वच्चो अथो अथो बलम् अथो इत्यथो बलमिति बलम् क्षिणोमि ब्रह्मणा ब्रह्मणा मित्राम् अमित्रानुत् उन्नयामि नयामि स्वान् स्वाम् अहम् अहमित्यहम् अन्नपतेऽन्नस्य अन्नपत इत्यन्न पते अन्नस्य नः नो देहि देह्यनमेवस्य अनमेवस्य शुष्मिनाः शुष्मिन इति शुष्मिनाः प्रदातारम् प्रदेहि प्रदातारम् तारिषः तारिष ऊर्जम् ऊर्जन्नः
नो देहि देहि द्विपदे द्विपदे चतुष्पदे द्विपद इति द्विपदे चतुष्पद इति चतुः पदे विश्वकर्मणे स्वाहा विश्वकर्मण इति विश्वकर्मणे स्वाहेति स्वाहा पुनस्त्रा पुनरिति पुनः आदित्याः आदित्या रुद्राः रुद्रावसावः वसावस्वम् समिन्धताम् इन्धताम् पुनः पुनर्ब्रह्माणाः ब्रह्माणो वसुनीथ वसुनीथ यज्ञैः वसुनीथेति वसु नीथ यज्ञैरिति यज्ञैः कृतेन त्वम् त्वम् तन्वम् तन्वम् वर्धयस्व अर्धयस्व सत्याः सत्याः सन्तु सन्तु यजमानस्य यजमानस्य कामाः कामाः स्वाहा स्वाहा